करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। एतस्य अधिकरणस्य अन्तिमं सूत्रमस्ति। तत्र महान् विचारः वर्तते। आदौ सूत्रस्य अर्थः, ततः परं वर्णकान्तरम् आरप्स्यते। सूत्रमस्ति अस्मिन्नस्य च तद्योगं शास्ति। इत्युक्ते इतोपि आनन्दमय शब्दः परमात्मनि एव भवितुम् अर्हति, न तु जीवे। कुतः? अस्मिन् आनन्दमये अस्य नाम अस्य जीवस्य च तद्योगं शास्ति। तद्योगो नाम मोक्षः, मुक्तिः। इत्युक्ते यदा नाम आनन्दमय प्रकरणम् इदं सूचयति, यदा एषः जीवः आनन्दमयेन सह यदा संयुक्तः भवति, संयुक्तो नाम तदात्मना यदा भवति, तदानीम् एषः जीवः मोक्षं प्राप्नोति, मुक्तिं प्राप्नोति। अतः जीवः मोक्ष प्राप्तकर्ता वर्तते, मोक्षः प्राप्यः वर्तते, तो आनन्दमयः प्राप्यः वर्तते। एतस्मात् कारणादपि प्रधाने अथवा जीवे आनन्दमय शब्दस्य प्रयोगः न भवितुम् अर्हति। तदेव भाष्यकारः सूचयन्ति। पठतु। इतश्च न प्रधाने जीवे वा आनन्दमय शब्दः। इदानीं पक्षद्वयमपि निराक्रियते। प्रधानस्य पक्षः कथं निराकृतः? कामाच्च नानुमानापेक्षा। कामात् नाम ईक्षणात्। अत्र आनन्दमयः आदौ ईक्षणं करोति इति श्रूयते, सोकामयत इति। अतः अचेतनस्य प्रधानस्य ईक्षण असम्भवात् आनन्दमयः प्रधानं न भवितुम् अर्हति, जीवः अपि न भवितुम् अर्हति। जीवस्य निराकरणं सूत्रं किमासीत्? जीवस्य निराकरणं नेतरोऽनुपपत्तेः तदासीत् किल? न इतरः अनुपपत्तेः, तद् जीवस्य निराकरणमासीत् तत्र। अत एव अत्र उच्यते कि इतश्च न प्रधाने जीवे वा आनन्दमय शब्दः। कुतः? पठ्यताम्। इदानीं सूत्रस्य अर्थः उच्यते। यस्मात् अस्मिन् आनन्दमये प्रकृति। अस्मिन् सूत्रे प्रथमं पदमस्ति अस्मिन्। अस्मिन् कस्मिन्? अस्मिन् आनन्दमये, है ना? प्रकृत आत्मनि नाम प्रकृते आत्मनि। आनन्दमयः इदानीं प्रकृते कः अस्ति? आत्मा वर्तते। तस्मिन्, है ना, आत्मनि नाम आनन्दमये प्रतिबुद्धस्य अस्य जीवस्य। इदानीं सूत्रे द्वितीयं पदमस्ति अस्य। अस्मिन् अस्य अस्य नाम जीवस्य। कीदृशस्य जीवस्य? प्रतिबुद्धस्य। अस्य नाम प्रतिबुद्धस्य नाम आनन्दमय विषयक प्रबोधवतः जीवस्य। कि आनन्दमयः कः इति यस्य प्रबोधः वर्तते, एतादृशस्य जीवस्य, कि आनन्दमयः परमात्मा एव अस्ति इति यस्य ज्ञानमस्ति, तादृशस्य विज्ञानवतः जीवस्य प्रतिबुद्धस्य जीवस्य, है ना, तद्योगं शास्ति। सूत्रस्थं पदद्वयं तद्योगं शास्ति। शास्ति नाम वदति। तद्योगं तस्य व्युत्पत्तिः प्रदर्श्यते। तदात्मना योगः तद्योगः, तदात्मना योगः। इत्युक्ते कः अर्थः? तदात्मना योगः इत्युक्ते आनन्दमयेन सह तादात्म्यसम्बन्धः अथवा आनन्दमयेन सह तादात्म्यं, है ना, तत् तादृशः सम्बन्धः तदात्मना योगः तदुच्यते। तद्योगः इत्युक्ते तद्भावापत्तिः, तद्भावापत्तिः, आनन्दमय भावापत्तिः इत्युक्ते अहमेव ब्रह्मास्मि इति भावापत्तिः। तदेव मुक्तिः इत्यर्थः। एतादृशं तद्योगं शास्ति। किं शास्ति? शास्त्रं। किं शास्त्रं? यदा ह्यवेश एतस्मिन् अदृश्ये अनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते, अथ सो भयं गतो भवति।
यदा ह्वेष एतस्मिन् उदरम् अन्तरं कुरुते अथ तस्य भयं भवति इति शास्त्रं वदति। शास्त्रं किं वदति? यदा हि एव एषः प्रतिबुद्धः जीवः यदा अभयं प्रतिष्ठां विन्दते, न अभयं प्रतिष्ठां विन्दते, न कुत्र अभयं प्रतिष्ठां विन्दते? एतस्मिन् कस्मिन्? तर्हि तस्य बहूनि विशेषणानि दत्तानि। एतस्मिन् अदृश्ये, न अदृश्ये नाम स्थूल प्रपंच शून्ये, एतस्मिन् नाम आत्मनि, आनंदमये आत्मनि। कीदृशे? अदृश्ये नाम स्थूल प्रपंच शून्ये, अनात्म्ये, न अनात्म्ये नाम लिंग शरीर रहिते, है ना, आत्म संबंधम आत्म्यम, है ना, आत्म संबंधम आत्म्यम, है ना, नाम लिंग शरीरम। तस्मिन् अनात्म्ये लिंग शरीर रहिते, ना, तस्मिन् लिंग शरीर रहिते, ना। अनन्तरम अनिरुक्ते, निरुक्तं नाम शब्द शक्यम, शब्देन यस्य निरूपणं कर्तुं शक्यते तद् शब्द शक्यं भवति। अनिरुक्तं नाम शब्दाशक्यं, नाम शब्देनपि यस्य निरूपणं कर्तुं न शक्यते, यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इत्यादि श्रुतयः तत्र, है ना। अतः शब्द शक्यं निरुक्तं तद् भिन्ने अनिरुक्ते। अनिलयने, अनिलयने नाम निशेष लय स्थानं निलयनम् इति उच्यते, नाम माया। अतः निलयनं नाम माया, इत्युक्ते मायायामेव सर्वं प्रतिष्ठितम् अस्ति, किन्तु अयम् आत्मा तद्रहितः वर्तते, इदं ब्रह्म तद्रहितम् अस्ति। अतः मायाशून्ये ब्रह्मणि यदा अभयं प्रतिष्ठां विन्दते, है ना, अभयं, है ना, अभयम् इत्युक्ते यथा अभयं यथा स्यात् तथा तदेव प्रतिष्ठां, प्रतिष्ठा इत्युक्ते मनसः उत्कृष्टाया वृत्तिः वर्तते। यदा सः विद्वान् एवं लभते अथ तदेव अभयं, तदानीं सः किं भवति? अथ सोभयं भवति, सोभयं गतो भवति, तदा सः अभयं, अभयं नाम ब्रह्म गतः भवति, स जीव ब्रह्म प्राप्नोति इत्यर्थः एवं। किन्तु यदा ह्यवेश एतस्मिन् उदरम् अन्तरं कुरुते, उदरं नाम अल्पम्, उदरम् इत्यत्र उदरम् इति एकं पदं नास्ति, उत् अरम् इति पदद्वयम् अस्ति। उत् इत्युक्ते अपि, अरम् इत्युक्ते अल्पम्, उत् इति अव्ययम् अस्ति, अपि इत्यर्थे। अतः उदरम् इत्युक्ते अस्माकं भोजनं यत्र गच्छति तद् उदरं नास्ति। उत् अरं किञ्चिदपि अन्तरं कुरुते, नाम यदा भेदः भवति, है ना, यदा एषः नर यदा स्वस्य ब्रह्मणा सह ईषदपि भेदं पश्यति तदानीम् अथ तस्य भयं भवति, तदानीं तस्य भयं भवति इति एतस्य मन्त्रस्य योजना, है ना। एकम् भवति नाम एतस्य अर्थः तदत्र इदानीम् उच्यते। यदा एतस्मिन् आनन्दमये अल्पमपि अन्तरं नाम कीदृशम् अन्तरम्? अतादात्म्यरूपम्। अतादात्म्यरूपम् इत्युक्ते ब्रह्म भिन्नम् अस्ति, अहं च भिन्नः इति अतादात्म्यरूपम् अन्तरं यदा कश्चित् नरः पश्यति तदा संसारभयात् न निवर्तते, संसारभयात् तस्य निवृत्तिः न भवति। यदा तु एतस्मिन् आनन्दमये निरन्तरं तादात्म्येन प्रतितिष्ठति यदा जीवः तदा संसारभयात् निवर्तते इति एतस्य मन्त्रस्य आशयः वर्तते। एतत् सर्वं कदा घटते? तदा उच्यते तच्च परमात्मपरिग्रहे घटते, न तच्च आनन्दमय शब्देन परमात्मपरिग्रहे एव घटते, न प्रधानपरिग्रहे। आनन्दमय शब्देन प्रधानस्य परिग्रहणं क्रियते तदानीम् एतत् सर्वं न घटते। केवलं नाम प्रधानेन सह तादात्म्य ज्ञानेन अपि संसारभयस्य नाशः न भवति, संसारभयात् निवृत्तिः नास्ति। अथवा जीवेन सह तादात्म्य भावेन अपि संसारभयात् निवृत्तिः नास्ति। अत्र तु श्रुतिः एतस्मिन् प्रकरणे श्रुतिः वदति यदा आनन्दमयेन सह एवं तादात्म्य भावं यदा कश्चित् प्राप्नोति तदा सः संसारभयात् निवृत्तः भवति।
एतत् सर्वमपि प्रधानपरिग्रहे वा जीवपरिग्रहे न घटति, केवलं परमात्मपरिग्रहे एव घटति। अतः निगमनम् अस्ति अत्र, तस्मात् आनन्दमयः परमात्मेति स्थितम्। एतावदेव एतद् आनन्दमयाधिकरणमस्ति। इदानीं भाष्यकारैः अत्र उच्यते इदं तु इह वक्तव्यम् इत्युक्ते एतस्य अधिकरणस्य यानि सूत्राणि सन्ति तेषाम् एतावता यः अर्थः प्रस्तुतः वर्तते सः अर्थः वृत्तिकाररीत्या वर्तते। एके आचार्याः आसन् वृत्तिकाराः, येषां निरूपणं पूर्वमपि आगतं। कुत्र? समन्वयाधिकरणे स्मर्यते किञ्चित्? कथं? सर्वेपि वेदान्ताः प्रतिपत्तिविधिविषयाः। सर्वेपि वेदान्ताः ब्रह्म समर्पयन्ति, ब्रह्म बोधयन्ति, किन्तु भाष्यकाराणां किं मतमस्ति? सर्वाणि वेदान्तवाक्यानि साक्षात् ब्रह्म बोधयन्ति। मीमांसकानां मतम् अस्ति सर्वाणि वेदान्तवाक्यानि कर्मद्वारा ब्रह्म बोधयन्ति, कर्मद्वारा तस्य कर्मणः यत् कर्ता वर्तते तं कर्तारं बोधयति, तत् कर्ता जीवः अथवा ब्रह्म या देवता भवितुमर्हति। वृत्तिकाराणां मतमस्ति कर्मद्वारा सर्वाणि वेदान्तवाक्यानि उपासनाविधिद्वारा प्रतिपत्तिविधिद्वारा ब्रह्म बोधयन्ति। इत्युक्ते सर्वाणि वेदान्तवाक्यानि ब्रह्मणः उपासनां बोधयन्ति, उपासनाद्वारा ब्रह्मज्ञानं भवति इति तेषां प्रक्रिया आसीत्। तदा तत्र वृत्तिकाराणां मतम् आगतम्। इदानीम् एतावता एतानि यानि आनन्दमय अधिकरणस्थानि सूत्राणि व्याख्यातानि तानि सर्वाणि वृत्तिकाररीत्या व्याख्यातानि सन्ति। इदानीं भाष्यकारेण तु इदानीं व्याख्यानं क्रियते। अतः एतावता यानि सूत्राणि येषां सूत्राणां व्याख्यानम् अस्माभिः पठितं तत्सर्वम् इदानीं पूर्वपक्षे तिष्ठति। इत्युक्ते शङ्करभगवत्पादानां मते इदानीम् आनन्दमयः परमात्मा नास्ति। तर्हि कः? तर्हि पश्यामः। अतः इतः परं यत् पठनीयमस्ति, अतः ततः पूर्वं यत् पठितमस्ति तद्विषये किञ्चित् जागरूकतया भाव्यम्। तर्हि पूर्वं कथं निरूपितं यत् जीवः नास्ति? पूर्वं जीवः नास्ति। पूर्वं तु नाम यः पक्षः आगतः जीवः, आनन्दमयः जीवः अथवा प्रधानस्य पक्षस्तु दुर्बल एव आसीत्, जीवः इति आनन्दमयः सः पक्षः आगतः। तस्य पक्षस्य निरूपणं वृत्तिकारेण कथं कृतमस्ति तद् भाष्यकारेण अत्र प्रदर्शितम्। यतोहि वृत्तिकारः भाष्यकारापेक्षया पूर्वाचार्यः आसन्, अतः तेषां किं मतम् अस्ति, तेषां मतं यद् उपलब्धं भवति तदत्र भाष्यकारेण प्रदर्श्यते। अनन्तरं एवं नास्ति यत् इतः पूर्वम् ईक्षत्यधिकरणे तु वृत्तिकारस्य नाम एव नागतम्। इत्युक्ते ईक्षत्यधिकरणे यद् वृत्तिकारेण उक्तमस्ति तत्र शङ्करभगवत्पादानां न कस्य विरोधः वर्तते। इत्युक्ते तत्रापि वृत्तिकारेण मतं उपस्थापितमासीत्, किन्तु तत्र तद्मतं सर्वात्मना शङ्करभगवत्पादानां मतानुकूलं वर्तते, तद् विरोधः नास्ति। यत्र विरोधः वर्तते तत्र शङ्करभगवत्पादाः सूचयन्ति। अन्यथा वृत्तिकारैरपि समग्रब्रह्मसूत्राणाम् उपरि वृत्तिः आसीत्। अतः तत् शङ्करभगवत्पादानां काले वृत्तिः आसीत्, इदानीं तु वृत्तिग्रन्थः नोपलभ्यते। एवम् अत्र श्लोकाः प्राप्यन्ते। कुत्र? दर्शयतु। एवं ये जो श्लोक है ना, ये श्लोक बहुत आपके काम के हैं, है ना। पूरे अधिकरण का सार है, वो सार यहाँ बता दिया गया है। मम अपि अत्र स्यात् कदाचित्। है ना। संसारी ब्रह्म वा आनन्दमयः संसार्ययं भवेत्, है ना। समग्रस्यापि अधिकरणस्य सारः अत्र वर्तते। इत्युक्ते अत्र एतस्मिन् अधिकरणे किम् अस्ति, कः विचारः कि संसारी ब्रह्म वा आनन्दमयः। आनन्दमयः कः? किं संसारी इत्युक्ते जीवः अस्ति उत ब्रह्म इति संशयः वर्तते। पूर्वपक्षः कः? संसार्ययं भवेत्, संसारी अयं भवेत्, अयम् आनन्दमयः कः भवेत्? संसारी भवेत् इति पूर्वपक्षः वर्तते। किमर्थं पूर्वपक्षी एवं वदति? विकारार्थमयट शब्दात्।
है न आनन्दमयः इत्यत्र मयट् विकारार्थकः वर्तते है न अनन्तरं अवयवोक्तितः है न प्रियादि अवयवानां योगः अपि आनन्दमयस्य अस्ति तस्मात् उक्तितः है न एषः पूर्वपक्षः जातः ततः परं सिद्धान्तपक्षः कः अभ्यासोपक्रमादिभ्यो अभ्यासः अनन्तरम् उपक्रमः है न आनन्दमयो अभ्यासात् आनन्द शब्दस्य ब्रह्मणि एव बहुकृत्वः अभ्यासः अस्ति अतः अभ्यासात् अपि च उपक्रमादिभ्यः उपक्रमः कथमस्ति है न ब्रह्म वेदाप्नोति परं सत्यं ज्ञानम् अनन्तं ब्रह्म एवं रूपेण एतस्य प्रकरणस्य उपक्रम इत्युक्ते आरम्भः वर्तते तस्मात् कारणात् ब्रह्मानन्दमयो भवेत् ब्रह्म आनन्दमयो भवेत् इति सिद्धान्तः वर्तते अनन्तरम् अत्र आनन्दमयः इत्यत्र मयट् शब्दः प्राचुर्यार्थो मयट् शब्दः कीदृशः वर्तते प्राचुर्यार्थः वर्तते अनन्तरं प्रियाद्याः ये प्रियाद्याः अवयवाः सन्ति प्रियाद्याः स्युः उपाधिगाः है न प्रियाद्याः अवयवाः ब्रह्मणः वास्तवरूपेण अवयवाः न सन्ति केवलम् उपाधिभूताः इति अवयवाः सन्ति एषः एतावता अस्माभिः यत् पठितमस्ति तद् द्वाभ्यां श्लोकाभ्याम् उक्तमस्ति पश्यतु इसलिए ये जो इसको हम क्या कहते हैं अधिकरणमाला ऐसा कुछ है इसका नाम प्रत्येकम् अधिकरणस्य आरम्भे एतदस्ति प्रत्येकम् अधिकरणस्य आरम्भे अस्ति अतः अधिकरणमाला वर्तते एतावता अस्माभिः पठितमस्ति तत् श्लोकद्वयमेव पश्यतु तस्य एतावता यत् पठितस्य सारः श्लोकद्वये वर्तते इदानीं वृत्तिकाररीत्या एतद् उक्त्वा भाष्यकाररीत्या द्वाभ्यां श्लोकाभ्यां पुनः अत्र संशयकः पूर्वपक्षः सिद्धान्तः एतत् सर्वं निरूप्यते कथं न अन्याङ्गं स्वप्रधानं वा ब्रह्मपुच्छम् इति श्रुतं स्याद् आनन्दमयस्याङ्गम् उच्चङ्गेत्वप्रसिद्धितः इदानीं किम् अस्ति अत्र भाष्यकारः एवम् अत्र निरूपणं कुर्वन्ति ममापि अत्र अस्ति भाष्यकारः एवं निरूपणं कुर्वन्ति कि अत्र ब्रह्मणः निरूपणम् अस्ति एतस्मिन् प्रकरणे ब्रह्मणः निरूपणम् अस्ति न कुतः आरभ्य ब्रह्मविदाप्नोति परं सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यारभ्य ब्रह्मणः एव निरूपणम् अस्ति किन्तु ब्रह्मणः निरूपणम् अत्र स्वप्रधानतया अस्ति अथवा अवयवप्रधानतया अस्ति ब्रह्मणः निरूपणं स्वप्रधानतया अस्ति अथवा अवयवप्रधानतया अस्ति इत्युक्ते ब्रह्मणः निरूपणे प्राधान्यं कस्य अस्ति अत्र किं ब्रह्मणः प्राधान्यम् अस्ति अथवा ब्रह्मणः एते सर्वेपि ब्रह्मणः अवयवाः अन्नमयादिकोशाः आनन्दमयपर्यन्तं सर्वेपि ब्रह्मणः अवयवाः सन्ति तर्हि किम् अवयवप्रधानं ब्रह्म अत्र निरूप्यते अथवा स्वप्रधानं ब्रह्म निरूप्यते चिन्तयतु कथं यथा अहम् एकं वाक्यं वदामि देवदत्तः आगच्छति इत्युक्ते अत्र आगमने कस्य प्राधान्यमस्ति देवदत्तस्य अस्ति किन्तु यदि अहं वदामि न वासस्वी कुण्डली शिखी देवदत्तः आगच्छति इत्युक्ते अत्र देवदत्तस्य आगमनं प्रधानं वर्तते किन्तु देवदत्तस्य यानि विशेषणानि सन्ति तेषां विशेषणानामपि अत्र प्राधान्यम् अस्ति तद्वदेव भाष्यकाराः अत्र विचारयन्ति कि यद्यपि एतस्मिन् प्रकरणे ब्रह्मणः एव निरूपणम् अस्ति जीवस्य तु अत्र प्रसङ्गः एव नास्ति वस्तुतः कुतः यतोहि ब्रह्मानन्दवल्ल्यां भृगुर्वै वारुणी यः भृगुः वर्तते सः वरुणं प्रति गच्छति अनन्तरम् अधीः भगवो ब्रह्मेति वदति न सः प्रार्थयते अधीः भगव हे भगव ब्रह्म अधीः ब्रह्मणः मम कृते बोधं कारयतु ब्रह्मज्ञानं ददातु इति तदानीम् एषः वरुणः वदति ब्रह्म विदाप्नोति परं सत्यं ज्ञानम् अनन्तं ब्रह्म अतः ब्रह्मणः एव प्रकरणमस्ति अतः तत्र प्रधानस्य वा जीवस्य तु प्रसङ्गः एव नास्ति समग्रे प्रकरणे ब्रह्मणः एव निरूपणमस्ति किन्तु ब्रह्मणः निरूपणम् अवयवप्रधानतया अस्ति अथवा स्वप्रधानतया अस्ति पूर्वपक्षी यत्र वदति ब्रह्मणः निरूपणम् अवयवप्रधानतया अस्ति भाष्यकाराणां मतमस्ति ब्रह्मणः निरूपणं स्वप्रधानतया अस्ति एतत् वृत्तिकाररीत्या निरूपितमस्ति इदानीं भगवत्पादाः किं कुर्वन्ति भगवत्पादास्तु वृत्तिकारमतसिद्धान्तं पूर्वपक्षीकृत्य एतावता वृत्तिकारमतं यत् पठितं तत् पूर्वपक्षीकृत्य
ब्रह्मपुच्छं प्रतिष्ठा एतस्य अधिकरणस्य विषयवाक्यम् अन्योन्यतरात्मा आनन्दमयः इति वृत्तिकारेण स्वीकृतं। भाष्यकाराः वदन्ति न तद्विषयवाक्यं नास्ति, अत्र विषयवाक्यमस्ति ब्रह्मपुच्छं प्रतिष्ठा इति एकं वाक्यम् आयाति। इति श्रुत्या पञ्चकोशविलक्षणं सर्वाधिष्ठानं ब्रह्म है न स्वप्रधानत्वेन प्रतिपाद्यते, न तु अवयवप्रधानत्वेन। एताद् पञ्चकोशविलक्षणम् अनन्तरं सर्वाधिष्ठानं, सर्वाधिष्ठानभूतं यद् ब्रह्म वर्तते तत् स्वप्रधानत्वेन प्रतिपाद्यते इति औपनिषदं सिद्धान्तं प्रतिपादयितुम् इदम् अधिकरणं प्रवृत्तम् इति भाष्यकाराः वदन्ति। अतः तन्मतानुसारेण इदानीमत्र एतत् सर्वं योज्यते। आनन्दमयोऽभ्यासात् इत्यारभ्य कथं तर्हि एतस्य अधिकरणस्य भाष्यकाररीत्या विषयवाक्यं किमस्ति? ब्रह्मपुच्छं प्रतिष्ठा इति विषयवाक्यम् अस्ति। एतद् विषयवाक्यं कथम् आगतमस्ति तद् भवद्भिः किञ्चित् द्रष्टव्यमस्ति। अस्माकं तैत्तिरीयोपनिषदि ब्रह्मानन्दवल्ली किल अत्र है न ब्रह्मविदाप्नोति परं है न सत्यं ज्ञानम् अनन्तं ब्रह्म है न एतत् सर्वम् उक्त्वा इदानीं विचारः कुत्र क्रियते? सर्वत्र। यथा स वा एष पुरुषः अन्नरसमयः इत्यत्र अन्नमयकोशः उक्तः, अनन्तरं तस्य अन्नमयकोशस्यापि अवयवाः उक्ताः। तस्य इदमेव शिरः, अयं दक्षिणः पक्षः, अयम् उत्तरः पक्षः, अयम् आत्मा, अनन्तरम् एतत् इदं पुच्छं प्रतिष्ठा एतत्। एवमेव मनोमयकोशस्य, प्राणमयकोशस्य, विज्ञानमयकोशस्य, अनन्तरम् आनन्दमयकोशस्य अत्र आगच्छामः। तदानीम् अत्र किमस्ति? अत्र उच्यते तस्य न अत्र अस्माकं वृत्तिकाररीत्या अत्र विषयवाक्यं किमस्ति? तर्हि अन्योन्यतरात्मा आनन्दमयः है न, अन्योन्यतरात्मा आनन्दमयः। ते अत्र विचारयन्ति एषः आनन्दमयः कः है न। तर्हि भाष्यकारः वदन्ति एतत् समग्रं प्रकरणं ब्रह्मणः एव वर्तते, तर्हि आनन्दमयः अत्र ब्रह्म एव वर्तते। अतः एतस्य अधिकरणस्य विषयवाक्यम् एतद् नास्ति, अपितु अत्र एतस्य आनन्दमयस्य अग्रे ये अवयवाः उक्ताः सन्ति, तस्य पुरुषस्य विदिताम् अन्वयं पुरुषविदः, तस्य प्रियमेव शिरः, मोदो दक्षिणः पक्षः, प्रमोदः उत्तरः पक्षः, आनन्दात्मा ब्रह्म पुच्छं प्रतिष्ठा। इदं वाक्यम् एतस्य अधिकरणस्य विषयवाक्यम् अस्ति। ब्रह्म पुच्छं प्रतिष्ठा इति विषयवाक्यम् अस्ति। तदेव अत्र उच्यते ब्रह्म पुच्छं प्रतिष्ठा इति वाक्यं विषयः। इत्युक्ते इदानीं ब्रह्म पुच्छम् इति श्रुतिः वर्तते। इति श्रुतिः किम् आनन्दमयस्य अवयवत्वेन ब्रह्म समर्पयति उत स्वप्रधानत्वेन इति संशयः। इत्युक्ते ब्रह्म पुच्छम् इति या श्रुतिः वर्तते, सा श्रुतिः एषः आनन्दमयः वर्तते, एतस्य आनन्दमयस्य इदं ब्रह्म पुच्छं किमपि एकम् अङ्गम् अस्ति इति रूपेण इयं श्रुतिः व्याख्यां करोति, समर्पयति, अथवा इदं वाक्यं स्वप्रधानत्वेन ब्रह्मणः निरूपणं करोति, आनन्दमयस्य निरूपणं करोति है न। तदानीं पूर्वपक्षी अत्र वदति है न कि यथा ईक्षत्यधिकरणे मुख्य ईक्षणात् ब्रह्मकारणत्वनिर्णयेन, यत्र ईक्षणशब्दस्य ईक्षत्यधिकरणे प्रयोगः अस्ति, तर्हि ईक्षणस्य तत्र अस्माभिः मुख्यः एव अर्थः स्वीकृतः, न तु गौणार्थः है न तस्मिन् श्रुतिवाक्ये। तद्वदेव पूर्वपक्षी वदति अत्रापि ब्रह्म पुच्छं प्रतिष्ठा, अत्रापि पुच्छं यानी हिंदी में कहते हैं पूंछ है न, तद् अत्रापि पुच्छम् इति शब्दस्य मुख्यः एव अर्थः स्वीकर्तव्यः, न तु गौणार्थः। ईक्षत्यधिकरणे बहुभिः तस्य ईक्षतेः ईक्षति इति श्रुतिवाक्यस्य मुख्य एव अर्थः स्वीकृतः, तर्हि अत्रापि मुख्य एव अर्थः स्वीक्रियताम्, अत्रापि गौणः अर्थः न स्वीक्रियताम् इति। अतः पूर्वपक्षी वदति कि ईक्षत्यधिकरणे मुख्येक्षणात् ब्रह्मकारणत्वनिर्णयेन गौण ईक्षणप्रायपाठो बाधितः। ब्रह्मवल्याम् अन्नमय पर्यायम् आरभ्य आनन्दमय पर्याय पर्यन्तं पुच्छ शब्दः प्रयुज्यते। सर्वत्र पुच्छ शब्दः प्रयुज्यते न। यथा अथर्वाङ्गी रसः पुच्छं प्रतिष्ठा, एवमेव योगः आत्मा मह पुच्छं प्रतिष्ठा। पुच्छम् इति शब्दः सर्वत्र पंचषु कोशेषु अपि पंचकोशपर्यायेषु प्रयुज्यते।
लोके पुच्छ शब्दः कुत्र रूढः? पुच्छ शब्दश्च लाङ्गूले रूढः। हा, एवं लाङ्गूले रूढः। अनन्तरम् अन्नमयादेः पक्षित्वेन रूपणात्। अनन्तरं श्रुतिषु किम् अस्ति कि अन्नमयादेः निरूपणं सर्वत्र पक्षिरूपेण कृतमस्ति। इत्युक्ते अन्नमयकोशः इत्युक्ते एवं किमपि उपरि यदा अस्माभिः आच्छादनं क्रियते तथा कोशः नास्ति, पक्षित्वे निरूपणमस्ति पञ्चानामपि। इदानीं पश्यतु, पक्षी इत्युक्ते किं करोति? आकाशे डयनं करोति किल पक्षी। आकाशे यदा पक्षी डयनं करोति तदा कथं डयनं करोति? तदा पक्षिणः आकारः कः भवति? तदा पक्षिणः एकः आकारः नाम तस्य एवं कश्चिद् अग्रे शिरः भवति, है न? अनन्तरं तस्य एकः मध्यभागः भवति, है न? तर्हि एषः अस्ति मध्यभागः, अनन्तरं शिरः, है न? अनन्तरं पुच्छं भवति तस्य, है न? अनन्तरम् एकः तस्य पक्षः भवति, एकः दक्षिणपक्षः भवति। अतः इदानीं पश्यतु, पञ्च वस्तुतः अत्र अवयवाः सन्ति। 1 2 3 4 5। एतेषु यदि किमपि एकं यदि न भवति तर्हि सः अग्रे गन्तुं न शक्नोति। अतः इदानीं पश्यतु, सर्वत्र उपनिषत्, सर्वत्र पञ्चमे कोशेषु यथा आनन्दमयः, तस्य आनन्दमयः आत्मा, अनन्तरं प्रियमेव शिरः, मोदः दक्षिणः पक्षः, प्रमोदः उत्तरः पक्षः, ब्रह्म आत्मा, आनंद आत्मा, आत्मा इत्युक्ते मध्यभाग, आनंद आत्मा, ब्रह्म उच्चं प्रतिष्ठा। एवं रूपेण एतेषां पञ्चकोशानामपि पक्षिरूपेण कल्पना कृता वर्तते। इदानीम् अतः अत्र भाष्यकारः वदन्ति कि सर्वत्र पुच्छ शब्दः लाङ्गुलार्थः इति वक्तुम् उचितम्। अथापि आनंदमय पदस्य वृत्तिकार सिद्धांत युक्त्या ब्रह्मपरत्वे निर्णीते पुच्छ शब्दस्य लाङ्गूले रूढस्यापि लक्षणया अवयवपरत्वम् आश्रियते। यद्यपि पुच्छ शब्दः लोके लाङ्गूले रूढः वर्तते, किन्तु अत्र तु लाङ्गुलम् इत्युक्ते पक्षिणः किं लाङ्गुलं भवति इत्युक्ते पुच्छम् इति पदस्य अर्थः अत्र लक्षणया अवयवः इति स्वीक्रियते। भगवत्पादीय मते अपि पुच्छ शब्दस्य लक्षणया आधारमात्रपरत्वम् अङ्गीक्रियते। भगवत्पादाः अपि अत्र पुच्छ शब्दस्य मुख्यार्थं न स्वीकुर्वन्ति, लाङ्गुलम् इति न स्वीकुर्वन्ति। ते पुच्छ इति शब्दस्य अर्थः आधारम् इति स्वीकुर्वन्ति, आधारमात्रं। उभयोः मतयोः पुच्छ शब्दस्य लाक्षणिकत्वं समानम् अस्ति। पूर्वेषु अन्नमयादिषु चतुर्षु पर्यायेषु अवयव प्राय पाठः दृश्यते। आनंदमय पर्याय तो पुच्छम् इति अवयव समभिव्याहृतं ब्रह्म आनंदमयस्य ब्रह्मणः अवयवः इति ब्रह्म पुच्छम् इति श्रुतिः बोधयति एवं। अतः पूर्वपक्षी इदानीम् अत्र किं वदति? सः पूर्वपक्षी एवं वदति, अत्र ब्रह्मणः बोधनम् अस्ति, ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मणः बोधनम् अस्ति, किन्तु अवयवसहितस्य ब्रह्मणः अत्र बोधनम् अस्ति। एवं पूर्वपक्षः अस्ति। तदेव अत्र उच्यते कि यद्यपि एषः पूर्वपक्षः अस्ति कि भगवत्पादीय मते पुच्छ शब्दस्य आधारमात्रपरत्वेपि ब्रह्मशब्दसमभिविहार उपपद्यते एव इति न शङ्कनीयम्। विशेष्य भूतम आनंदमयं प्रति ब्रह्मणः अवयवत्व प्रतीते न अवयव समभिव्याहृतं ब्रह्म, अवयव समभिव्याहृतम् अवयवेन सह कथितं यद् ब्रह्म वर्तते तद् स्वप्रधानं ब्रह्म न भवितुम् अर्हति। अतः अत्र अवयव प्रधानस्य ब्रह्मणः एव कथनमस्ति, न तु स्वप्रधानस्य ब्रह्मणः कथनम्। भाष्यकाराणां किं कथनमस्ति? सिद्धान्तस्तु अन्नमयादिषु चतुर्षु पर्यायेषु विकारार्थः मयट् इति भाष्यकाराः वदन्ति। अन्नमय प्राणमय मनोमय विज्ञानमय पर्यन्तं मयट् विकारार्थः वर्तते। तद् भाष्यकाराः अपि वदन्ति, वृत्तिकाराः अपि वदन्ति। अतः मयट् उभयवादी सम्प्रतिपन्नः। आनन्दमयः इत्यत्र वेदे आनन्द प्रातिपदिकात्, इदानीं वेदे किमस्ति कि आनंद इति प्रातिपदिकं स्वीक्रियते, तर्हि आनंद प्रातिपदिकात् विकारार्थे मयटः असंभवस्य,
है ना, आनंद इति प्रातिपदिकात् विकारार्थः मयटः न संभवति, है ना, वैदिक प्रक्रियायां पूर्वम उक्तत्वात् प्राचुर्यार्थको मयट प्रत्ययः एव संभवति इति प्रचुरानंदम यद ब्रह्म वर्तते तदेव आनंदमयः इति, है ना, यद उक्तम तद न इति भाष्यकारः वदन्ति, है ना। कथं तर्हि भाष्यकारः एवं वदन्ति वेदे अपि वृद्ध, है ना, बहुचक प्रकृतेः विकारार्थे मयट् दृश्यते। कथं दृश्यते तर्हि इयम् एका वैदिकी प्रक्रिया वर्तते। तैत्तिरीय संहितायां षष्ठे काण्डे द्वितीय प्रश्ने प्रथमे अनुवाके अत्र, है ना, अत्र एतद् दृश्यते, है ना, देवा वै या आहुति अजुः एवं, है ना, तत्र एषा वैदिकी प्रक्रिया वर्तते। अतः एते भाष्यकारः किं वदन्ति कि यदि अस्मिन् सूत्रे पूर्वसूत्राद् भाषायाम् इति अनुवृत्तिः क्रियते तदा वैदिकानां कार्मर्यमयादीनां शब्दानां विकारार्थक मयड् उपपादनं दूषकं स्यात्। अतः नित्यं वृद्धशरादिभ्यः इति सूत्रं लोकवेदसाधारणम्। अतः आनन्दमयः इत्यत्र विकारार्थक मयट् प्रत्ययः संभवति इति। अतः पूर्वेषु चतुर्षु पर्यायेषु विकारप्रायपाठात् इत्युक्ते आनन्दमयादारभ्य विज्ञानमयपर्यन्तं विकारप्रायपाठात् इत्युक्ते मयट् प्रत्ययः विकारार्थे प्रयुक्तः वर्तते। अतः विकारप्रायः पाठः तत्र अस्ति। तस्मात् पञ्चमे अपि आनन्दमय इत्यत्र पञ्चमे अपि पाठे आनन्दमयपर्याये विकारप्रायः पाठः न परित्यक्तव्यः इति भाष्यकाराणां मतम्। अतः भाष्यकाररीत्या इदानीं किम् आगतम्, आनन्दमयः इत्यत्रापि विकारार्थकः मयट् वर्तते। अनन्तरं कथं तदानीम् एते एवं वदन्ति यद् ब्रह्म मन्त्रवर्णे प्रकृतं सत्यं ज्ञानम् अनन्तं ब्रह्म तदेव ब्रह्म अत्रापि ब्रह्म पुच्छं प्रतिष्ठा इति उच्यते। अनन्तरं तस्य ब्रह्मणः ज्ञापनाय एव एते पञ्चकोशाः कल्प्यन्ते। कथं तद् विजिज्ञापयिष एव अन्नमयादयः आनन्दमयपर्यन्ताः पञ्चकोशाः कल्प्यन्ते इति भाष्यकारः वदन्ति इति। अपि च भाष्यकारः किं वदन्ति, न च एते प्रियशिरस्त्वादयो ब्रह्मधर्मः, प्रियमेव शिरः, मोदः दक्षिणपक्षः, प्रमोद उत्तरपक्ष इति ये प्रियशिरस्त्वादयो ये धर्मः उक्ताः सन्ति, एते धर्मः ब्रह्मधर्मः न सन्ति। एते कोशधर्मास्तु एते तस्य कोशस्य धर्मः सन्ति। अन्नमयकोशस्य इमे धर्मः, आनन्दमयकोशस्य इमे धर्मः सन्ति इत्युक्ते एते अवयवः एतस्य कोशस्य सन्ति, न तु ब्रह्मणः इति उपदिष्टम् अस्माभिः आनन्दमयो अभ्यासात् इत्यत्र, है ना। अपि च इदानीं प्रश्नः वर्तते पुनः कि तर्हि यदि ब्रह्मधर्मः न सन्ति, अन्नमयादारभ्य आनन्दमय पर्यन्ता ये धर्मः उक्ताः सन्ति ते प्रियशिरस्त्वादयः धर्मः यदि ब्रह्मणः न सन्ति तर्हि अत्र किमर्थम् उक्तः, एतस्मिन् उपनिषद् मन्त्रे किमर्थम् उक्तः? तदा भाष्यकारः वदन्ति परस्मिन् ब्रह्मणि यत् परं ब्रह्म वर्तते तत् प्रागेव उक्तमस्ति, यतो वाचो निवर्तन्ते अप्राप्य मनसा सह, अपि च मनसापि तस्य कल्पना कर्तुं न शक्यते। अतः तद् ब्रह्म जिज्ञासोः चेतसि कथम् आविर्भवेत् तदुच्यते परस्मिन् ब्रह्मणि चित्तावत्तारोपाय मात्रत्वेन परिकल्प्यन्ते। नाम यत् परब्रह्म वर्तते तद् ब्रह्म जिज्ञासोः चेतसि यथा आविर्भूतं भवेत्, अतः तदर्थं काचित् कल्पना आवश्यकी वर्तते। तदर्थम् एते पञ्चकोशाः परिकल्प्यन्ते न द्रष्टव्यत्वेन, न तु वस्तुतः ब्रह्मणः इमे पञ्चकोशाः सन्ति अथवा ब्रह्मणः एतादृशाः अवयवाः अथवा धर्मः सन्ति इति द्रष्टव्यत्वेन न, केवलं चित्तसमाधानाय एव इमे कोशाः कल्प्यन्ते। यथा योगशास्त्रे समाधिः मुख्यं प्रयोजनं भवति, किन्तु ततः पूर्वं धारणा ध्यान एतत् सर्वं किमर्थम्? इदानीं धारणा, देशबन्धचित्तस्य धारणा इति क्रियते, तर्हि कुत्रचित् दीपः वर्तते वा उदितः सूर्यः वर्तते, बाह्यं किमपि एकं
स्थानम् अस्माभिः स्वीक्रियते अथवा आन्तरिकं किमपि स्थानं स्वीक्रियते, तत्र धारणा क्रियते। किमर्थं? चित्तैकाग्र्यसम्पादनाय। यदि बहिः किमपि अस्माभिः अधिष्ठानं न स्वीक्रियते अथवा आन्तरिकं किमपि अधिष्ठानं न स्वीक्रियते, तदानीं चेतसः ऐकाग्र्यं सम्पादयितुं न शक्यते। अतः चित्तस्य ऐकाग्र्यसम्पादनाय अस्माभिः बहिः किमपि स्थानं तत् परिकल्प्यते। तद्वदेव तद् ब्रह्मणि अपि चित्तस्य आरोपमात्रा, ब्रह्मणि चित्तस्य आरोपः भवेत्, तदर्थम् इमे पञ्चकोशाः परिकल्प्यन्ते, न तु द्रष्टव्यत्वेन इति भाष्यकाराणां मतमस्ति। अतः इति भगवत्पादीयं मतमस्ति। अनन्तरं कथं तदा अत्र एते भाष्यकारः वदन्ति कि लोके अतिशयित सत्वमय्यां अन्तःकरणवृत्तौ, इत्युक्ते यदा अन्तःकरणे अत्यन्तं सातिशयं यदा सत्वं भवति, सातिशयं सत्वं नाम तत् सत्वं रजस्तमोभ्याम् अनभिभूतं यदा सत्वं न सत्वगुणः, सत्वं यदा अन्तःकरणवृत्तौ प्रतिफलितं भवति, तदा प्रतिफलितं साक्षिणमेव आनन्दं वदन्ति। इत्युक्ते तदेव आनन्दः लोके। आनन्दः इत्युक्ते रजस्तमोभ्याम् अनभिभूतं यत् सत्वं वर्तते, तदेव सत्वं लोके आनन्द इति शब्देन निगद्यते। लौकिकम् उदाहरणं दीयते कि चरमणि द्वीपिनं हन्ति, चरमणि द्वीपिनं हन्ति, तद् साहित्ये व्याकरणे उदाहरणम् आयाति। कः अर्थः? द्वीपी कः? गजः। कोई हाथी को मारता है ना? क्यों मारता है? चरमणि, चर्म के लिए, खाने के लिए नहीं, बस उसका चमड़ा मिल जाए मोटा मोटा खूब लंबा, मजबूत हो जाता है। हाँ, इसलिए वो तो ये चरमणि द्वीपिनं हन्ति इत्यत्र यथा हनन क्रियायाः फलभूतं किम् अस्ति? चर्म अस्ति। यथा हनन क्रिया चर्म, यथा हनन क्रियायाः कारणं भवति, तथा साक्षीभूत आनन्दस्य कृते एव सुखमय्याः वृत्तेः उपपाद्यत्वात् साक्ष्यानन्दः तद् उपाधिभूतवृत्तेः कारणं भवति इति साक्ष्यानन्दोपाधिभूता सत्वमयी या सुखवृत्तिः वर्तते सा आनन्दकार्यं भवति। अतः आनन्दमयपदेन सुखवृत्ति सामान्यं मिथ्यात्मा प्रतिपाद्यते इति भाष्यकाराणां मतम् अस्ति। ततः परं एतेषां सर्वेषामपि सूत्राणाम् अत्र ते अर्थं कुर्वन्ति। अतः एवं रूपेण इदानीम् अग्रे यद् भाष्यम् अस्ति तद् भाष्यम् अत्यन्तं जागरूकतया पठनीयम्। अन्यथा कः संशयः, कः पूर्वपक्षः, कः उत्तरः पक्षः, तत् सर्वात्मना न ज्ञायते। अत एव इदानीं तत् श्लोकेषु आगच्छतु कि अन्याङ्गं स्वप्रधानं वा ब्रह्मपुच्छमिति श्रुतं, कि ब्रह्मपुच्छम् इति यद् श्रुतम् अस्ति तद् अन्याङ्गं श्रुतम् अस्ति अथवा स्वप्रधानं श्रुतम् अस्ति। इत्युक्ते ब्रह्मपुच्छं प्रतिष्ठा इति श्रुतिवाक्यम् अवयवप्रधानं ब्रह्म बोधयति अथवा स्वप्रधानं ब्रह्म बोधयति इति। तदा पूर्वपक्षी वदति स्याद् आनन्दमयस्याङ्गं पुच्छे अङ्गत्व प्रसिद्धितः। पुच्छम् इति किञ्चित् अङ्गम् अस्ति, अतः पुच्छे अङ्गत्व प्रसिद्धितः आनन्दमयस्य ब्रह्म आनन्दमयस्य अङ्गं स्यात् इति। तदा सिद्धान्तः वर्तते लाङ्गूल असम्भवाद् अत्र पुच्छ शब्देन रूढार्थः लाङ्गूलार्थः इति स्वीकर्तुं न शक्यते, तस्य न सम्भवति। अतः पुच्छेन आधारलक्षणा, पुच्छ इति शब्दस्य आधारमात्रे लक्षणा क्रियते, तेन आनन्दमयो जीवः। तदानीम् इदानीं भाष्यकाररीत्या आनन्दमयः वस्तुतः जीवः, आनन्दमयो जीवः अस्मिन् आश्रितः, अतः प्रधानता अस्मिन् अत्र आनन्दमयः जीवः आश्रितः वर्तते, अतः अत्र स्वप्रधानं ब्रह्म बोध्यते। इदानीम् आनन्दमयः जीवः किमर्थं? यतोहि यदा आनन्दमय एतस्य तैत्तिरीयोपनिषत् प्रकरणस्य यदा अन्ते यदा अस्माभिः पठ्यते तदा अन्ते एवं वाक्यम् आगच्छति आनन्दमयमपि उपसङ्क्राम्य। इत्युक्ते एषः यः जीवः वर्तते, एषः जीवः अपि आनन्दमयस्य उपसङ्क्रमणं करोति, ततः अपि अग्रे गच्छति। यदि आनन्दमयः ब्रह्म स्यात् तर्हि ब्रह्मणः अग्रे किमपि नास्ति, न गन्तुं शक्यते। किन्तु अत्र उपनिषत् किं वदति? एषः यः जीवः वर्तते सः आनन्दमयमपि उपसङ्क्रामति।
इत्युक्ते तर्हि आनन्दमयः जीवः परमात्मा नास्ति, वस्तुतः सः जीव एव अस्ति इति भाष्यकाराणां मतमस्ति। तत्र पश्यतु, केवलम् एकमेव पदमस्ति, एकः एव शब्दः वर्तते, तथा तत्र कथम् एवं विचारः भवति। तद्वयम् अग्रिमकक्षायां पठामः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः।